Keep your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Om. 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 ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ व्याभ्यां विना न पश्यन्ति सिद्धास्वान्तस्थमीश्वरम् वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणम् यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते चन्द्रः सर्वत्र वन्द्यते नीलाम्बुजश्यामलकोमलाङ्गं सीतासमारोपितवामभागम् पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथं लालदेहलालीलसे अरुधरि लाल लंगूर वज्रदेहदानवदलन जय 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 कपिसूर यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। गोष्पदीकृतवाराशिं मशकीकृतराक्षसम् रामायण महामालारत्नं वन्दे नीलात्मजम् शान्तं शाश्वतमप्रमेयं मनघं निर्वाणशान्तिप्रदम् ब्रह्मा शम्भुफणीन्द्रसेव्यमनिशं वेदान्तवेद्यं विभुम् रामाख्यं जगदीश्वरं सुरगुरुं मायामनुष्यं हरिम्
वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणिम् नान्या स्पृहा रघुपते हृदये स्मदीये सत्यं वदामि च भवानखिलान्तरात्मा भक्तिं प्रयच्छ रघुपुङ्गवनिर्भरां मे कामादिदोषरहितं कुरु मानसं च अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानम् ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशम् रघुपतिप्रियभक्तम् वातजातम् नमामि वातजातम् नमामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Sundarkanda session from Nayaki. We have completed first two sargas. Today straight away we'll get into the third sarga. Those who want to volunteer, please raise your hands. Simpati, we'll start first, okay? Thritiya sarga. सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सलम्बशिखरे लम्बे लम्बतो यदसन्निभे त्वमास्थाय मेधावी हनुमान् मारुतात्मजः सत्वमास्थाय मेधावी हनुमान् मारुतात्मजः सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सत्वमास्थाय मेधावी हनुमान् मारुतात्मजः सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सत्त्वमास्थाय मेधावी हनुमान् मारुतात्मजः निशिलङ्का महासत्त्वो विवेश कपिकुञ्जरः निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः रम्यकाननतो याढ्यां पुरीं रावणपालिताम् रम्यकाननतोयाढ्यां पुरीं रावणपालिताम् निशीलङ्कां महासत्त्वो विवेश कपिकुञ्जरः रम्यकाननतोयाढ्यां पुरीं रावणपालिताम् निशिलङ्का महासत्त्वो विवेश कपिकुञ्जरः रम्यकाननतो याढ्यां पुरीं रावणपालिताम् शारदाम्बुधरप्रख्यैर्भवनैरुपशोभिताम् शारदाम्बुधरप्रख्यैर्भवनैरुपशोभिताम् सागरोपमनिर्घोषां सागरानिलसेविताम् सागरोपमनिर्घोषां सागरानिलसेविताम् शारदाम्बुधरप्रख्यैर्भवनैरुपशोभिताम् सागरोपमनिर्घोषां सागरानिलसेविताम्. That Dvitva over here is there, Sharadambudhara Pratyaya. That we have to remember. Remember the Mahaprana of Sharadambudhara, that the Mahaprana, Rap Pratyayir, that Tha is a Mahaprana. So keeping Dvitva also and following the Mahaprana, we have to chant, and also Bhavanayir, that Bha is a Mahaprana. So quite tricky in that space. So please mark over there. शारदाम्बुधरप्रख्यैर्भवनैरुपशोभिताम् सागरोपमनिर्घोषां सागरानिलसेविताम् सुपुष्टबलसम्पुष्टां यथैव विटपावतीम् सुपुष्टबलसम्पुष्टा यथैव विटपावतीम् चारुतोरणनिर्यूहां पाण्डुरद्वारतोरणाम् चारुतोरणनिर्ह्यूहां
पाण्डुरद्वारतोरणाम् सुपुष्टबलसम्पुष्ट यथैव विटपावतीम् चारुतोरणनिर्यूहां पाण्डुरद्वारतोरणाम् So supushtabala sampushtai yatheva, that anuswara is becoming nyakara, and pandu radvara, that ra is getting a dvitva. सुपुष्टबल संपुष्टां यथैव विटपावतीं चारुतोरण निर्यूहां पाण्डुरद्वारतोरणां भुजगाचरितां गुप्तां शुभां भोगवतीमिव भुजगाचरितां गुप्तां शुभां भोगवतीमिव तां सविद्युद्घनाकीर्णां ज्योतिर्गणनिषेविताम् तां सविद्युद्घनाकीर्णां ज्योतिर्गणनिषेवितां भुजगाचरितां गुप्तां शुभां भोगवतीमिव तां सविद्युद्घनाकीर्णां गणनिषेविताम् भुजगाचरितां गुप्तां शुभां भोगवतीमिव तां सविद्युद्घनाकीर्णां ज्योतिर्गणनिषेवितां चण्डमारुतनिर्ह्लादां यथा चाप्यमरावतीम् चण्डमारुतनिर्ह्लाद्यां यथा चाप्यमरावतीम् शातकुम्भेन महता प्राकारेणाभिसंवृताम् शातकुम्भेन महता प्राकारेणाभिसंवृताम् चण्डमारुतनिर्ह्लाद्यां यथा चाप्यमरावतीम् शातकुम्भेन महता प्राकारेणाभिसंवृताम् चण्डमारुतनिर्ह्लादां यथा चाप्यमरावतीम् शातकुम्भेन महता प्राकारेणाभिसंवृताम् किङ्किणीजालघोषाभिः पातकाभिरलङ्कृताम् किङ्किणीजालघोषाभिः isn't it Pataka, I said pataka, sorry. किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टः प्राकारमभिपेदिवान् आसाद्य सहसा हृष्टः प्राकारमभिपेदिवान् किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टः प्राकारमभिपेदिवान् किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टः प्राकारमभिपेदिवान्. If anybody is feeling this is going too fast, please feel free to stop and ask the pronunciation in between if you have not understood. Since we have discussed all the rules, I feel that all of you are familiar with Mahaprana, Dvitva, and so we are continuing. But anybody feeling fast, please stop me and make me chant anything you need or you want to chant and verify anything. Okay. Let's continue. Vismayavishta-hridayah purim-alokya sarvataha. विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैदूर्यकृतभेदिकैः जाम्बूनदमयैर्द्वारैर्वैदूर्यकृतवेदिकैः विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैदूर्यकृतवेदिकैः मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैदूर्यकृतवेदिकैः
वज्रस्फटिकमुक्ताभिर्मणिकुट्टिमभूषितैः वज्रस्फटिकमुक्ताभिर्मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैराजतामलपाण्डुरैः तप्तहाटकनिर्यूहैराजतामलपाण्डुरैः वज्रस्फटिकमुक्ताभिर्मणिकुटिमभूषितैः Instead of kutima, say kuttima. Double tap. वज्रस्फटिकमुक्ताभिर्मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैराजतामलपाण्डुरैः Vajra Sphatika Muktabhir Mani Kuttima. Double tap. Kuttima. So Mani is any Murdhani Nakara, Rasva Nakara, Kuttima Ku and T are Rasva, and Bhu Mahaprana Dirgha. Shri is a Murdhani Shakara, Taihi. Vajra Sphatika Muktabhir Mani Kuttima Bhushitaihi. Only for Bhu we are pausing. Otherwise, all before that were Hasva. Taptahatakaniryuhai Vaiduryakrutasopanaisphatikam वैदूर्यकृतसोपानैस्फाटिकान्तरपांसुभिः Charu Sanjavanopetah Khamivoत्पतितैः शुभैः चारुसञ्जवनोपेतैः खमिवोत्पतितैः शुभैः वैदूर्यकृतसोपानैस्फाटिकान्तरपांसुभिः चारुसञ्जवनोपेतैः खमिवोत्पतितैः शुभैः Thank you, Lataji. Nikhilaji. Those who want to volunteer, please raise hands so that I can have a final count of how many verses per person. Lalitama, if you have joined late and you're wondering whether you should raise or not, please raise so that I'll distribute the verses accordingly. We'll do 7 verses, Nikhilaji. क्रौञ्च बर्हिण सङ्घुष्टैराजहंसनिषेवितैः क्रौञ्चबर्हिणसङ्घुष्टैराजहंसनिषेवितैः सूर्याभरणनिर्घोषैः सर्वतः परिनादिताम् सूर्यभरणनिर्घोषैः सर्वतः परिनादिताम् क्रौञ्चबर्हिणसङ्घुष्टैराजहंसनिषेवितैः सूर्यभरणनिर्घोषैः सर्वतः परिनादिताम् क्रौञ्च बर्हिण सङ्घुष्टैराजहंसनिषेवितैः तूर्याभरणनिर्घोषैः सर्वतः परिनादिताम्. So we'll have to remember Turya to keep Dirgha. Turya, if we say, then the tune will go off. We will be searching for that one extra beat for the rest. Vasvokasara-प्रतिमां समीक्ष्य नगरीं ततः अस्वोकसारपरितां समीक्ष्य नगरीं ततः परितां प्रतिमां परिप्रतितं प्रतिमा प्रतिमां समीक्ष्य नगरीं ततः क्षमिवोत्पतितां लङ्कां जहर्ष हनुमान् कपिः क्षमिवोत्पतिताल्लङ्कां जहर्ष हनुमान् कपिः वस्वोकसारप्रतिमां समीक्ष्य नगरीं ततः क्षमिवोत्पतिताल्लङ्कां जहर्ष हनुमान् कपिः करेक्ट वस्वोकसारप्रतिमां सारप्रतिमा द्वित्वा over there वस्वोकसारप्रतिमां समीक्ष्य नगरीं ततः
खमिवोत्पतितां लङ्कां जहर्ष हनुमान् कपिः तां समीक्ष्य पुरीं लङ्कां राक्षसाधिपते शुभाम्. So in the previous and over here also, before Lanka, whenever that anuswara is coming, that anuswara is becoming L. Before L, any anuswara is L. We have to not forget L with the Chandra Bindu. So it should go nasal. L, L. तां समीक्ष्य स पुरीं लङ्कां You said extra, sir. तां समीक्ष्य पुरीं लङ्कां राक्षसाधिपते शुभाम् अनुत्तमां वृद्धिमती चिन्तयामास वीर्यवान्. अनुत्तमां वृद्धिमतीं चिन्तयामास वीर्यवान् तां समीक्ष्य पुरीं लङ्कां राक्षसाधिपते शुभाम् अनुत्तमां वृद्धिमतीं चिन्तयामास वीर्यवान्. Correct. तां समीक्ष्य पुरीं लङ्कां राक्षसाधिपते शुभाम् अनुत्तमां वृद्धिमतीं चिन्तयामास वीर्यवान्. नेयमन्येन नगरी शक्या दर्शयितुं बलात्. नेयमन्येन नगरे शक्या दर्शयितुं बलात् रक्षिता रावणबलैरुद्यतायुधपाणिभिः. रक्षिता रावणबलैरुद्यतायुधपाणिभिः नेयमन्येन नगरे शक्या घर्षयितुं बलात् रक्षिता रावणबलैरुद्यतायुधपाणिभिः उद्यता रावणबलैरुद्यता. रक्षिता रावणबलैरुद्यतायुधपाणिभिः. Correct. नेयमन्येन नगरी शक्या दर्शयितुं बलात् रक्षिता रावणबलैरुद्यतायुधपाणिभिः. कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः. कुमिदाङ्गदयोर्वापि सुषेणस्य महाकपेः प्रसिद्धेयं भवेद् भूमिर्मैन्दद्विविदयोरपि. भूमिर्मैन्दद्विविद. Over there is a dvitva. प्रसिद्धेयं भवेद् भूमिर्मैन्दद्विविदयोरपि. प्रसिद्धेयं भवेद् भूमिर्मैन्द्यद्विविधयोरपि प्रसिद्धेयं भवेद् भूमिर्मैन्दद्विविधयोरपि. That whole verse. sorry. कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः प्रसिद्धेयं भवेद् भूमिर्मैन्दद्विविधयोरपि. Correct. कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः प्रसिद्धेयं भवेद् भूमिर्मैन्दद्विविधयोरपि. विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः. विवस्वतस्तनूजस्य हरेशस्य कुशपर्ण कुशपर्वणः. विवस्वतस्तनूजस्य हरेशस्य हरेश्च not हरेशस्य हरेश्च. विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः. Correct. वृक्षस्य कपि मुख्यस्य मम चैव गतिर्भवेत्. वृक्षस्य कपि मुख्यस्य मम चैव गतिर्भवेत्. विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः वृक्षस्य कपि not वृक्षस्य वृक्षस्य. वृक्षस्य कपि मुख्यस्य मम चैव गतिर्भवेत्. Correct. विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः
वृक्षस्य कपि मुख्यस्य मम चैव गतिर्भवेत् समीक्ष च महाबाहो राघवस्य पराक्रमम् समीक्ष्यस्य च महाबाहो राघवस्य पराक्रमम् लक्ष्मणस्य च विक्रान्तमभवत् प्रीतिमान् कपिः लक्ष्मणस्य च विक्रान्तमभवत् प्रतिमान् कपिः विक्रान्तम् अभवत् स विक्रान्तमभवत् प्रीतिमान् कपिः लक्ष्मणस्य च विक्रान्तमभवत् प्रीतिमान् कपिः समीक्ष्यस्य च महाबाहो राघवस्य पराक्रमम् लक्ष्मणस्य च विक्रान्तमभवत् प्रीतिमान् कपिः. So when you pause, don't start with ma bhavat. When that ma has gone, so abhavat preetim. Good. I'll try. Yeah, you want to read again? Read that last line again. लक्ष्मणस्य च विक्रान्तमभवत् प्रीतिमान् कपिः. Correct. Now, correct. Thank you, Nikhila ji. Radha Krishnan ji, next 7 verses. ताम्रत्नवसनोपेताङ्गोष्ठागारावतंसिकाम् ताम्रत्नवसनोपेतां गोष्ठागारावतंसिकाम् Correct. यन्त्रागारस्तनीमृद्धां प्रमदामिव भूषिताम् यन्त्रागारस्तनीमृद्धां प्रमदामिव भूषितां तां रत्नवसनोपेतां गोष्ठागारवतंसिकां यन्त्रागारस्तनीमृद्धां प्रमदामिव भूषिताम् Correct. ताम्रत्नवसनोपेताङ्गोष्ठागारावतंसिकाम् यन्त्रागारस्तनीमृद्धां प्रमदामिव भूषिताम् तान्नष्टतिमिरान् दीपैर्भास्वरैश्च महाग्रहैः तां नष्टतिमिरां दीपैर्भास्वरैश्च महाग्रहैः Correct. Yeah. Correct. You want to say again? तां नष्टतिमिरां दीपैर्भास्वरैश्च महाग्रहैः ग्रहैः नगरीं राक्षसेन्द्रस्य सददर्श महाकपिः नगरीं राक्षसेन्द्रस्य सददर्श महाकपिः तां नष्टतिमिरां दीपैर्भास्वरैश्च महाग्रहैः नगरीं राक्षसेन्द्रस्य सददर्श महाकपिः Correct. तान्नष्टतिमिरान् दीपैर्भास्वरैश्च महाग्रहैः नगरीं राक्षसेन्द्रस्य सददर्श महाकपिः अथ सा हरिशार्दूलं प्रविशन्तं महाकपिम् अथ सा हरिशार्दूलं प्रविशन्तं महाकपिम् नगरी स्वेन रूपेण ददर्श पवनात्मजम् नगरी स्वेन रूपेण ददर्श पवनात्मजम् अथ सा हरिशार्दूलं प्रविशन्तं महाकपिम् नगरी स्वेन रूपेण ददर्श पवनात्मजम् Correct. अथ सा हरिशार्दूलं प्रविशन्तं महाकपिम् नगरी स्वेन रूपेण ददर्श पवनात्मजम् सा तं हरिवरं दृष्ट्वा लङ्का रावणपालिता सा तं हरिवरं दृष्ट्वा लङ्का रावणपालिता स्वयमेवोत्थिता तत्र विकृताननदर्शना स्वयमेवोत्थिता तत्र विकृताननदर्शना सा तं हरिवरं दृष्ट्वा लङ्का रावणपालिता
स्वयमे स्वयमेवोत्थितादत्र विकृताननदर्शना तातं हरिवरं दृष्ट्वा लङ्का रावणपालिता स्वयमेवोत्थिता तत्र विकृताननदर्शना पुरस्तात् तस्य वीरस्य वायुसूनोरतिष्ठत पुरस्तात् तस्य वीरस्य वायुसूनोरधिष्ठत मुञ्चमाना महानादमब्रवीत् पवनात्मजम् मुञ्जमाना महानादमब्रवीत् पवनात्मजम् पुरस्तात् तस्य वीरस्य वायुसूनोरधिष्ठित तिष्ठि न तिष्ठ पुरस्तात् तस्य वीरस्य वायुसूनोरधिष्ठत मुञ्जमाना महानादमब्रवीत् पवनात्मजम् Correct. Mahanadam abravit. There is a dvitva there. Purastat tasya veerasya vayusunoratishthat munchamana mahanadam abravit pavanatmajam kastvankena cha karyena iha prapto. Iha prapto was a dvitva. Sorry. Kastvankena cha karyena iha prapto vanalaya. कस्त्वङ्केन च कार्येण इह प्राप्तो वनालय Correct. कथयस्वेह यत्तत्त्वं यावत् प्राणाधरन्ति ते कथयस्वेह यत्तत्त्वं यावत् प्राणाधरन्ति ते कस्त्वङ्केन च कार्येण इह प्राप्तो वनालय कथयस्वेव यत्तत्त्वं यावत् स्वेव नो स्वेह कथयस्वेह कथयस्वेह यत्तत्त्वं यावत् प्राणाधरन्ति ते Correct. कस्त्वङ्केन च कार्येण इह प्राप्तो वनालय कथयस्वेह यत्तत्त्वं यावत् प्राणाधरन्ति ते न शक्यं खल्वियं लङ्का प्रवेष्टुं वानरत्वया न शक्यं खल्वियं लङ्का प्रवेष्टुं वानरत्वया खल्वियं लङ्का अनुस्वारास् लकार न न शक् न शक्यं खल्वियं लङ्का प्रवेष्टुं वानरत्वया Correct. रक्षिता रावणबलैरभिगुप्ता समन्ततः रक्षिता रावणबलैरभिगुप्ता समन्ततः न शक्यं खल्वियं न शक्यं खल्वियं लङ्का प्रवेष्टुं वानरत्वया रक्षिता रावणबलैरभिगुप्ता समन्ततः Thank you, Radha Krishnan ji. Next 7 verses, Gayatri Ma. अथ तामब्रवीद्वीरो हनुमानग्रतस्थिताम् तथामब्रवीद्वीरो हनुमानग्रतस्थिताम् स्थि is Mahaprana, ta is Alpaprana. सीताम् कथयिष्यामि तत्तत्त्वं यन्मां त्वं परिपृच्छसे कथयिष्यामि तत्तत्त्वं यन्मां त्वं परिपृश्यसे अथ पृच्छसे अथ तामब्रवीद्वीरो हनुमानग्रतस्थिताम् कथयिष्यामि तत्तत्त्वं यन्मां त्वं परिपृच्छसे कथयिष्यामि अथ तामब्रवीद्वीरो हनुमानग्रतस्थिताम् कथयिष्यामि तत्तत्त्वं यन्मां त्वं परिपृच्छसे का त्वं विरूपनयना पुरद्वारेव तिष्ठसे
का त्वं विरूपनयना पुरद्वारेव तिष्ठसे ठसे ठ महाप्राण तिष्ठसे Correct. So avatiष्ठसे किमर्थं चापि मां क्रोधान् निर्भरत्स्यसि दारुणे किमर्थं निर्भर्त स यसि क्रोधान् निर्भर्त स यसि दारुणे ओके चापि मां क्रोधान् निर्भर्त्सयसि दारुणे का त्वं विरूपनयना पुरद्वारेव तिष्ठसे किमर्थं चापि मां क्रोधान् निर्भर्त्सयसि दारुणे का त्वं विरूपनयना पुरद्वारे द्वित्वा पुरद्वारेव तिष्ठसे ठसे not ठसे किमर्थं चापि मां क्रोधान् निर्भर्त्सयसि दारुणे निर्भर्त् स यसि भर्त् निर्भर्त्सयसि दारुणे हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी वाच वचनं क्रुद्धा परुषं पवनात्मजम् उवाच वचनं क्रुद्धा परुषं पवनात्मजम् बाध महाप्राण क्रुद्धा sorry yes उवाच वचनं क्रुद्धा परुषं पवनात्मजम् sorry madam no call me Varsha only don't call madam full verse हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् very good हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञाप्रतीक्षा दुर्धर्षा रक्षामि नगरीमिमाम् आज्ञाप्रतीक्षा दुर्दर्शा रक्षामि नगरीमिमाम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञाप्रतीक्षा दुर्दर्शा रक्षामि नगरीमिमाम् दुर्धर्षा दुर्धर्षा अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञाप्रतीक्षा दुर्धर्षा रक्षामि नगरीमिमाम् न शक्यं मामवज्ञाय प्रवेष्टुं नगरीमिमाम् न शक्यं मामवज्ञाय प्रवेष्टुं नगरीमिमाम् अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया स्वप्स्यसे अद्य प्राणे द्य प्राणाद्वित्वा परित्यक्त रीद्वित्वा स्वप्स्यसे अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया अद्य प्राणैः परित्यक्तः
स्वस्य सेनिघतो मया Adya prane, there one dvitva, parityakta swapsyase. That is, that visarga is sa. Prana is parityakta, that is pa, because of pa is there. But the next one should be sakara. Say the second line again. अद्य प्राणैः परित्यक्तः स्वपस्य Swapa. No, don't say swapa. Pa is half. Swap. Say only swap and don't say swapa. स्वप्स्य सेनिघतो मया न शक्यं मामवज्ञाय प्रवेष्टुं नगरीमिमाम् अद्य प्राणैः परित्यक्तः स्वप्स्य सेनिघतो मया Fantastic. Perfect. न शक्यं मामवज्ञाय avadnyaya praveshtum is also dvitva. न शक्यं मामवज्ञाय, vadnyaya is also dvitva. Nyaya praveshtum is also dvitva. न शक्यं, shakya sha is also dvitva. न शक्यं मामवज्ञाय प्रवेष्टुं नगरीमिमाम् अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया. 3 dvitvas in the first line, 2 dvitvas in the second line. Mark it and keep, we will forget it. Next one. Aham hi nagari lanka swayameva plavangamam meva plavangamam. अहं हि नगरी लङ्का स्वयमेव प्लवङ्गम. Very good. Sarvatah parirakshami ataste kathitam maya. सर्वतः परिरक्षामि अधस्ते कथितं मया. Not khati, not khati, kathi. कथितं Ah. कथितम्. अहं हि नगरी लङ्का स्वयं. Not lanka, lanka. Alpa prana. अहं हि नगरी लङ्का स्वयमेव प्लवङ्गम सर्वतः परिरक्षामि अतस्ते कथितं मया. Kathitam maya. Aham hi nagari lanka swayameva plavangama sarvatah parirakshami ataste kathitam maya. Parirакшами. That rakshami is ra is also dvitva because sha is always conjunct. Next one. Lankaya vachanau shrutva hanuman marutatmajaha. लङ्काया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितः शैल इवापरः. यत्नवान् स हरिश्रेष्ठः स्थितः शैल इवापरः. लङ्काया वचनं श्रुत्वा हनुमान् मारुतात्मजः Hanuman because nu is short. Lankaya vachanam shrutva Hanuman. लङ्काया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितः शैल इवापरः. Thank you, Gadrima. That was good. Very well done. Venkateshi, next 7 verses. Sorry, I have to chant that. Lankaya vachanam shrutva Hanuman marutatmajaha yatnavan saharishreshtha sthita shaila ivaparaha satam stri rupa vikrutan drishtva vanara pungavaha. सतां स्त्रीरूप विकृतां दृष्टा वानर पुंगवः. Krutan drishtva.
दृष्ट्वा सतां स्त्रीरूपविकृतान् दृष्ट्वा वानरपुङ्गवः आबभाषेथ मेधावी सत्त्ववान् प्लवगर्षभः आबभाषेथ मेधावी सत्त्ववान् प्लवगर्षभः सतां स्त्रीरूप विकृतान् दृष्ट्वा वानरपुङ्गवः आबभाषेथ मेधावी सत्त्ववान् प्लवगर्षभः Good. सतां स्त्रीरूपविकृतान् दृष्ट्वा वानरपुङ्गवः आबभाषेथ मेधावी सत्त्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीं लङ्कां साट्प्राकारतोरणाम् द्रक्ष्यामि नगरीं लङ्कां साट्टप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे द्रक्ष्यामि नगरीं लङ्का साट्टप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे. So mark this verse. There are so many things. Drakshyami, not drakshami, drakshyami. Ya sound has to come. Nagari lankam. Re dirgha anuswaras lakara should happen. Lankam anuswaras makara. Satta prakara. Ta is double and also dvitva because pro is a conjunct. Sat Takara Toranam. That na is a murdhani nakara. Ityartham. E is a dvitva because tya is a conjunct. Ityarthamiha sampraptaf visargaspakara parang anuswaras ngakara like ganga. That ngakara kau, not ka or not ko. Kau. Tu is a dirgha. Kau tu. Halau anuswaras makara hime. He is short and me is long. So many things are there. Mark it over there. Drakshyani nagari lankam satta prakara toranam ityarthamiha sampraptah parang kautuhalau hime vananyupavanani halankaya kananani cha वनान्युपवनानीह लङ्कायां काननानि च लङ्कायाः काननानि च लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनौ हि मे सर्वतो गृहमुख्यानि द्रष्टुमागमन इमे वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनौ इमे वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनौ हि मे तस्य तद्वचनौ श्रुत्वा लङ्का सा कामरूपिणी तस्य तद्वचनौ श्रुत्वा लङ्का सा कामरूपिणी ऊय एव पुनर्वाक्यं बभाषे परुषाक्षरम् भूय एव पुनर्वाक्यं बभाषे परुषाक्षरम् तस्य तद्वचनौ श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यं बभाषे परुषाक्षरम्. Very good.
तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यं बभाषे परुषाक्षरम् मामनिर्जित्य दुर्बुद्धे राक्षसेश्वर पालिता मामनिर्जित्य दुर्बुद्धे राक्षसेश्वर पालिताम् न शक्यं ह्यद्य ते द्रष्टुं पुरीयं वानराधम न शक्यं हीद्यते द्रष्टुं पुरीयं वानराधम मामनिर्जित्य दुर्बुद्धे राक्षसेश्वर पालिता न शक्यं हीद्य हे द्रष्टुं पुरीयं वानराधम मामनिर्जित्य दुर्बुद्धे राक्षसेश्वर पालिता न शक्यं ह्यद्य ते द्रष्टुं पुरीयं वानराधम ततः स हरिशार्दूलस्तामुवाच निशाचरीम् ततः स हरिशार्दूलस्तामुवाच निशाचरीम् दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथा गतम् दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथा गतम् ततः स हरिशार्दूलस्तामुवाच निशाचरीम् दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथा गतम् ततः स हरिशार्दूलस्तामुवाच निशाचरीम् दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथा गतम् ततः कृत्वा महानादं सा वै लङ्का भयङ्करम् ततः कृत्वा महानादं सा वै लङ्का भयङ्करम् तलेन वानरश्रेष्ठं ताडयामास वेगिता कलेन वानरश्रेष्ठं ताडयामास वेगिता ततः कृत्वा महानादं सा वै लङ्का भयङ्करम् कलेन वानरं ताडयामास वेगिता. Thank you, Venkatesh. Satya. But let me chant the 38th verse. ततः कृत्वा महानादं सा वै लङ्का भयङ्करम् तलेन वानरश्रेष्ठं ताडयामास वेगिता ततः स हरिशार्दूलो लङ्कया ताडितो भृशम् ततः स हरिशार्दूलो लङ्कया ताडितो भृशम् Very good. ननादसु महानादं वीर्यवान् मारुतात्मजः ननादसु महानादं वीर्यवान् मारुतात्मजः ततः स हरिशार्दूलो लङ्कया ताडितो भृशम् ननादसु महानादं वीर्यवान् मारुतात्मजः. Excellent. Today you're looking same like that 5th standard girl, not the 10th standard. I'm remembering that form. ततः स हरिशार्दूलो लङ्कया ताडितो भृशम् ननादसु महानादं वीर्यवान् मारुतात्मजः ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः Correct. मुष्टिनामभिजघानैनां हनुमान् क्रोधमूर्छितः
मुष्टिनाभिजघानैनौ हनुमान् क्रोधमुच्छितः मूर्छितः मूर्छितः Hmm. ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिजघानैनौ हनुमान् मूर्छितः क्रोधर I think krodham मूर्छितः. The rekha should have been on cha and not on mu. That's why it is that. So it's a print mistake. मूर्छितः. The rekha should be on cha and not on mu. मुष्टिनाभिजघानैनौ हनुमान् क्रोधमूर्छितः Correct. ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिजघानैनौ हनुमान् क्रोधमूर्छितः स्त्रीचेति मन्यमानेन नातिक्रोधः स्वयं कृतः स्त्री चेति मन्यमानेन नातिक्रोधः स्वयं कृतः करेक्ट सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी विह्वलाङ्गी सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी करेक्ट पपात सहसा भूमौ विकृतानन दर्शना पपात सहसा भूमौ विकृतानन दर्शना स्त्री चेति मन्यमानेन नातिक्रोधः स्वयं कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ विकृताननदर्शना भूमौ न भूमौ भूलान् मौला भूमौ विकृताननदर्शना करेक्ट स्त्री चेति मन्यमानेन नातिक्रोधः स्वयं कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ विकृतानन दर्शना ततस्तु हनुमान् वीरस्तान् दृष्ट्वा विनिपातिताम् ततस्तु हनुमान् वीरस्तां दृष्ट्वा विनिपातिताम् तान् दृष्ट्वा ततस्तु हनुमान् वीरस्तां दृष्ट्वा विनिपातिताम् Don't say taun, say tan because the is there. So anuswara for that varga is na. So tan drishta. वीरस्तान् दृष्ट्वा विनिपातिताम् Correct. कृपाञ्चकार तेजस्वी मन्यमान स्त्रियञ्च ताम् पाञ्चकार तेजस्वी मन्यमान स्त्रियञ्च ताम् Correct. ततस्तु हनुमान् वीरस्तान् दृष्ट्वा विनिपातिताम् कृपाञ्चकार तेजस्वी मन्यमान स्त्रियञ्च ताम् ततस्तु हनुमान् वीरस्तान् दृष्ट्वा विनिपातिताम् कृपाञ्चकार तेजस्वी मन्यमान स्त्रियञ्च ताम् ततो वै भृशमुद्विग्ना लङ्का सा गद्गदाक्षरम् ततो वै वृषमुद्विग्ना लङ्का सा गदाक्षरम् उवाचागर्वितं वाक्यं हनुमन्तं प्लवङ्गमम् उवाचागर्वितं वाक्यं हनुमन्तं प्लवङ्गमम्
ततो वैभृशमुद्विग्ना लङ्का सा गताक्षरम् उवाचागर्वितं वाक्यं हनुमन्तं प्लवङ्गमम्. Good. ततो वै भृशमुद्विग्ना लङ्का सा गद्गदाक्षरम् उवाचागर्वितं वाक्यं हनुमन्तं प्लवङ्गमम् प्रसीद सुमहाबाहो त्रायस्व हरिसत्तम. प्रसीद सुमहाबाहो त्रायस्व हरिसत्तमम्. Tama. सत्तम. Say again. प्रसीद सुमहाबाहो त्रायस्व हरिसत्तम. Correct. समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः. समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः. प्रसीद सुमहाबाहो त्रायस्व हरिसत्तम. समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः. Very good. प्रसीद सुमहाबाहो त्रायस्व हरिसत्तम. समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः. अहं तु नगरी लङ्का स्वयमेव प्लवङ्गम. अहं तु नगरी लङ्का स्वयमेव प्लवङ्गम. Correct. निर्जिताहं त्वया वीरविक्रमेण महाबल. निर्जितान् त्वया निर्जिता both ni and g short. निर्जिताहं त्वया. निर्जिताहं त्वया वीरविक्रमेण महाबला. अहं तु नगरी लङ्का स्वयमेव प्लवङ्गम. निर्जिताहं त्वया वीरविक्रमेण महाबला. Excellent. Good to have you. Very nicely done. Thank you, Sharadha. Lalita Ma, Thank you. last 6. Thank you, my dear. Last 6 verses and the last line. Idam cha tathyam shrunu me bruvantya vai harishwara. इदं च तथ्यं शृणु मे ब्रुवन्त्या वै हरीश्वर स्वयं स्वयं भुवा दत्तं वरदानं यथा मम. स्वयं स्वयं भुवा दत्तं वरदानं यथा मम. इदं च तथ्यं शृणु मे ब्रुवन्त्या वै हरीश्वर स्वयं स्वयं भुवा दत्तं वरदानं यथा मम. इदं च तथ्यं शृणु मे ब्रुवन्त्या वै हरीश्वर स्वयं स्वयं भुवा दत्तं वरदानं यथा मम. यदा त्वां वानरः कश्चिद् विक्रमाद्वशमानयेत्. यदा त्वां वानरः कश्चित् विक्रमात् वशमानयेत् तदा त्वया हि विज्ञेयं रक्षसां भयमागतम्. तदा त्वया हि विज्ञेयं रक्षसां भयमागतम्. यदा त्वां वानरः कश्चित् विक्रमात् वशमानयेत् तदा त्वया हि विज्ञेयं रक्षसां भयमागतम्. यदा त्वां वानरः कश्चिद् विक्रमाद्वशमानयेत् तदा त्वया हि विज्ञेयं रक्षसां भयमागतम्. स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात्. स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात्. स्वयं
स्वयं भूविहितः सत्यो न तस्यास्ति व्यतिक्रमः Tasyastivyati. There is also for vya that ti will go into dvitva. स्वयं भूविहितः सत्यो न तस्यास्ति व्यतिक्रमः Correct. स हि मे समयः सौम्य स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयं भूविहितः सत्यो न तस्यास्ति व्यतिक्रमः Very good. So tasyastivyati. Vya is a dvitva. Ti is a short sound. So tivya should happen. Same thing. Kra is a conjunct. Ti is a short sound. So tikramaha. So tivya, tikra. Both are dvitvas over there. That you have to mark. Otherwise it will be forgotten. Sahi me samaya saumya prapto dyatava darshanat. स्वयं भूविहितः सत्यो न तस्यास्ति व्यतिक्रमः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसाञ्चैव सर्वेषां विनाशः समुपागतः रक्षसाञ्चैव सर्वेषां विनाशः समुपागतः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसाञ्चैव सर्वेषां विनाशः समुपागतः गुड सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसाञ्चैव सर्वेषां विनाशः समुपागतः प्रविश्य हरिश्रेष्ठपुरीं रावणपालिताम् तत्प्रविश्य हरिश्रेष्ठपुरीं रावणपालिताम् हरिश्रेष्ठ री is a dvitva because shra is a conjunct. तत्प्रविश्य हरिश्रेष्ठपुरीं रावणपालिताम् Not sakara, not sa, but sha. Harishreshtha. तत्प्रविश्य हरिश्रेष्ठपुरीं रावणपालिताम् You're saying Harisreshtha, not Haris, but Harish. Shakara should come because in Shrestha it is Sh and a R and not Sa and a R. It's Shra, Shri and not Sri. तत्प्रविश्य No, your Shre is coming correct. Harish is not coming. तत्प्रविश्य हरिश्रेष्ठपुरीं रावणपालिताम् Correct. Vidhatsva sarvakaryaani yani yani havanchasi. विधत्स्व सर्वकार्याणि यानि यानीह वाञ्छसि तत्प्रविश्य हरिश्रेष्ठपुरीं रावणपालिताम् विधत्स्व सर्वकार्याणि यानि यानीह वाञ्छसि Vidhatsva, that Mahaprana of Dha should also come. विधत्स्व सर्वकार्याणि यानि यानीह वाञ्छसि. Yes, Vanchasi. Everybody can mark this verse. Harishreshtha. Harish. Shra is a conjunct. Ri is a Rasva sound. So Rish has to happen. Purim. Ri should be Dirgha over there. Anuswara Makara. Ravana. Vidhatsva. Dha is a Mahaprana. Yani first Yani, that knee is short. Second Yaniha, that knee is Dirgha. Yani Yaniha. So we have to show the difference. Vanchasi. Cha Mahaprana has to be maintained. C has to be cut off as a Rasva sound. So many things are there. Tat pravishya Harishrestha Puri. Harishrestha. And not, because when we're saying Harishre, that Tha Mahaprana will become Ta. So mark that Tha as a Mahaprana. Tat pravishya, and Pravi. V is also Dvitva because Sha is a conjunct. Tat pravishya, Vishya, that we will have a pressure.
तत्प्रविश्य हरिश्रेष्ठ पुरीं रावणपालितां विधत्स्व सर्वकार्याणि यानि यानि वाञ्छसि. Karyani, Murdhani Nakara should come. Yani Yani, that is the dental Nakara. So that also has to come. Mark this. Last but not, yeah, the last not least. Pravishya Shapopahatam Harishwara. प्रविश्य शापोपहतां हरीश्वर Purim Shubham Rakshasa Mukhyapalitam. पुरीं शुभां राक्षसमुख्यपालिताम् Yadruchaya Tvam Janakatmajam Satim. यदृच्छया त्वं जनकात्मजां सतीम् विमार्ग सर्वत्र गतो यथा सुखम्. विमार्ग सर्वत्र गतो यथा सुखम् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः. हरि ओम् तत्सत्. सुन्दरकाण्डे तृतीयः सर्गः हरि ओम् तत्सत् प्रविश्य शापोपहतां हरीश्वर पुरीं शुभां राक्षसमुख्यपालिताम् यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथा सुखम् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः हरि ओम् तत्सत्. Thank you, Lalitama. प्रविश्य शापोपहतां हरीश्वर. What was that one? प्रविश्य शापोपहतां हरीश्वर पुरीं शुभां राक्षसमुख्यपालितां यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथा सुखम्. ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः. हरि ओम् तत्सत्. श्री सीतारामचन्द्रार्पणमस्तु. With his immense krupa, though there were 51 verses, good. All of you chanted so well that we could complete it on time and leave for daily Gita. 2 minutes are still there. Next week, of course, we will complete the Chaturtha Sarga very easily saying this speed because there are only 30 verses. And fifth Sarga, if it was a regular tune, we would have finished, but we are not sure because the verses are longer. Let us see. Otherwise, we will leave it half, but we will try to complete the fifth Sarga as well. Let's end for today and then meet next Tuesday. Om Purnamada Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate. Om Shanti Shanti Shanti. Harihi Om. Shri Gurubhyo Namaha. Harihi Om. Shri Sita Ramachandrarpanamastu. Thank you everyone. Those who feel it is going fast, please have full freedom to stop the class anytime. Ask the pronunciations. Go only forward when you understand it. So when it's not stopped, I'm assuming that everybody are able to chant and are chanting well. Or if you feel shy to stop the class, don't feel shy to message me and ask privately if any pronunciation you're missing. But if this is the speed, then fantastic. We'll do this work very easily with Hanuman's Bala and Krupa. Thank you everyone. See you all next week. Hari Om. Hari Om. Thank you. Hari Om Shanti. Hari Om, my sweetheart. Hari Om. Bless you abundantly. Thank you, Auntie. Hari Om. Hari Om, darling.